नारायणा अखिलगुरो भगवन्नमस्ते नारयणीयम् दशकम् एवदूत्यम् गत्वा सान्दीपनिमद चतुःषष्टिमात्रैरहोभिः सर्वज्ञस्त्वम् सह मुसलिना सर्वविद्या गृहीत्वा पुत्रं नष्टम् यमनिलयनाधाहृदं दक्षिणार्थम् दत्वा तस्मै निजपुरमगाः नादयन् पाञ्चजन्यम् स्मृत्वा स्मृत्वा पशुपसुदृशः प्रेमभारप्रणुन्नाः कारुण्येन त्वमपि विवशः प्राहिणोरुद्धवन्तम् किञ्जामुष्मै परमसुहृदे भक्तवर्यायतासाम् भक्त्युद्रेहम् सकलभुवने दुर्लभं दर्शयिष्यन् तुन्माहात्म्यप्रदिमपिशुनम् गोकुलम् प्राप्य सायं त्वद्वार्ताभिः बहुसरमयामास नन्दम् यशोदाम् प्रादृष्ट्वा मणिमयरदम् सङ्गिताः पङ्गजाख्यः श्रुत्वा प्राप्तम् भवदनुचरम् त्यक्तकार्या समीयुः दृष्ट्वा चैनम् तदुपमलसद्वेषभूषाभिरामम् स्मृत्वा स्मृत्वा तव विलसिदान्युच्चकैस्तानि तानि रुद्धालापाः कथमपि पुनर्गद्गदाम् वाच सौजन्यादीन् निजपरबिदामप्यलम् विस्मरन्द्यः श्रीमन् किम् त्वम् पितृजनकृते प्रेषितोऽनुदयेन सौ कान्दो नगरसुदृशाम् आहरेनातपायाः आश्लेषाणाम् अमृतवपुषो हन्ददे चुम्बनानाम् कुहकवचसाम् विस्मरे कान्दका वा रासक्रीडालुळिदलितम् मन्दोद्भिन्नश्रमजलगणम् लोभनीयम् त्वदङ्गम् कारुण्याब्दे सकृदपि समालिङ्गितुम् दर्शयेति प्रेमोन्मादाद् भुवनमदन मदन त्वद्ब्रियास्त्वा विलेपुः एवम् प्रायैर्विवशवचनैः आकुलगोपिकास्ताः त्वत्सन्देशेः प्रकृतिमनयत् सोदविज्ञानगर्भैः भूयस्ताभिर्मुदिदमदिभिः त्वन्मयीभिर्वधूभिः भी तत्तद्वार्ता सरसमनयत् कानि त्वत्प्रोगानैकी सहिदमनिशम् सर्वदोगेककृत्यम् त्वद्दात्तव प्रसरदिमिदख सैव चोत्स्वाफलापाः चेष्टाप्रायस्त्वदनुकृदयख त्वन्मयम् सर्वमेवम् दृष्ट्वा तत्रव्यमुखदधिगम् विस्मयादुद्दवोऽयम् दायामि प्रियतममिदं मत्प्रियैवम् ब्रवीदि त्वं किम् मौनम् कलयसि सखि मानिनी मत्प्रियेव इत्यादेव प्रवदति सखि त्वत्प्रियो निर्जने माम् इत्थम् वादैः अरमयदयम् त्वत्प्रियामुत्पलाक्षी येषा गमनम् केवलम् कार्यभाराद् विश्लेषेऽपि स्मरण दृढता सम्भवा मास्तु खेदः ब्रह्मानन्दे मिलति न चिरात् सङ्गमो वा वियोगः तुल्यो तव गिरा सोकरो निर्व्यतास्ताः भक्तिः सकलभुवने नेचिता न श्रुदा वा हिंशास्रौखैः किमिकतबसा गोपिकाव्यो नमोऽस्तु इत्यानन्दाकुलमुपगदम् गोकुलादुदवन्तम् दृष्ट्वा ृष्टो गुरुपुरपदे पाहि माम् आमयोखाद् सर्वत्र गोविन्दनाम सङ्गीर्तनं गोविन्दा गोविन्द नारायणा अखिल गुरो भगवन् नमस्ते हरे कृष्ण गुरुवायरप्प नारायण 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 loka samasta sukino bavandu loka samasta sukino bavandu loka samasta sukino bavandu hare Krishna uruguay